श्री उच्छिष्ट गणेशस्तवराजः श्री गणेशाय नमः। देव्योवाच पूजां ते हनया स्तुत्यां स्तुवीत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्री युगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवंद्यं सुकृतैकगम्यं स्तंभेरमास्यं ननु चंद्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वंदे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चंद्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपोवन्तान्नः पितुर जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देवकुमार संघेः क्रीडन् कुमारं जितवान्निजेन करेण चोत्तोल्यननर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तम श्रोत्रताले रपसारयन्तं स्मरेद् गजास्यं निजहृत्सरोजे विश्वेशमौले स्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्म मातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नं आलिङ्गितं चारुरुचा मृगाख्यां संभोगलोलं मदविह्वलांगं विघ्नौघविध्वंससक्तमेकम् नमामि कांतं द्विरदाननं तं हेरंब उद्यद्रविकोटिकांतं पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदा तं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां
सर्वैश्च वंद्यं न च तस्य वंद्यः स्थाणुः परम रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या समाहित प्रीतिरतीव शुद्धः संसेव्यते चोन्दिरयानितान्तं दारिद्र्य संघं सविदारयेन्नः पूजां ते हनया स्तुत्यां स्तुवीत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रृणीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवंद्यं सुकृतैकगम्यं स्तंभेरमास्यं ननु चंद्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिशिंचते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वंदे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चंद्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुरजटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देव कुमार संघेः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद् गजास्यं निजहृत्सरोजे विश्वेशमौले स्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नं आलिङ्गितं चारुरुचा मृगाख्यां संभोगलोलं मदविह्वलांगं विघ्नौघविध्वंससक्तमेकं नमामि कांतं द्विरदाननं तं हेरंब उद्यद्रविकोटिकांतं पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं
विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते ह्यनया स्तुत्यां स्तुवीतगणनायकम् नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रीणीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडम् विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुर जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहरतु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देव कुमार संघे क्रीडन कुमारं जितवान् निजेन करेण चोत्तोल्यननर्त्यरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तम श्रोत्रताले रपसारयन्तं स्मरेद् गजास्यं निजहृत्सरोजे विश्वेशमौले स्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्थितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागम् सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाख्या संभोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंससक्तमेकम् नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तं पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्
तपोभिरुग्रं मनसा स्मरामि क्रीडा तटान्ते जलधा विभास्ये वेला जले लंबपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहित प्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते ह्यनया स्तुत्यां स्तुवीत गणनायकम् नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडम् विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुर जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देव कुमार संघे क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यनर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तम श्रोत्र ताले रपसारयन्तं स्मरेद् गजास्यं निज हृत् सरोजे विश्वेशमौले स्थित जुहनु कन्या जलं गृहीत्वा निज पुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तित मुखः सपायात् स्तम्भेरमास्यं घृष्णाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नं आलिङ्गितं चारुरुचा मृगाख्यां संभोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंससक्तमेकम् नमामि कांतं द्विरदाननं तं हेरंब उद्यद्रविकोटिकांतं पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः
द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस् तपोभिरुग्रं मनसा स्मरामि क्रीडा तटान्ते जलधा विभास्ये वेला जले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या समाहित प्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते हनया स्तुत्यां स्तुवीतगणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रृणीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरवास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुर्जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देवकुमार संघेः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्थितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागम् सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाख्यां संभोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंससक्तमेकम् नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तं
पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते ह्यनया स्तुत्यां स्तुवीतगणनायकम् नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडम् विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुर जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देव कुमार संघेः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद् गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्थितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागम् सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्म मातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नं
आलिंगितं चारुरुचा मृगाख्या संभोगलोलं मदविह्वलांगं विघ्नौघ विध्वंसस सक्तमेकं नमामि कांतं द्विरदाननं तं हेरंब उद्यद्रविकोटिकांतं पञ्चाननेनापि विचुंबितास्यः मुनीन सुरान भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहित प्रीतिरतीव शुद्धः संसेव्यते चोन्दिरयानितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते हनया स्तुत्यां स्तुवीतगणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रृणीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोवन्तान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीद्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घेः क्रीडन् कुमारं जितवान्निजेन करेण चोत्तोल्यननर्त्यरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लगनां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौले स्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्थितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोऽस्तु
सिंचामनागम शिशुभावमाप्तम केनापि सत्कारणतो धरित्र्याम वक्तारमाद्यम नियमादिकानाम लोकैकवंद्यम प्रणमामि विघ्नम आलिंगितम चारु रुचा मृगाख्या संभोगलोलम मद विह्वलांगम विघ्नौग विध्वंस सशक्तमेकम नमामि कांतम द्विरदाननम तम हेरंब उद्यद्रविकोटिकांतम पंचाननेनापि विचुंबितास्यह मुनीन सुरान भक्त जनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यह द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस् तपोभिरुग्रं मनसा स्मरामि क्रीडा तटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते ह्यनया स्तुत्यां स्तुवीतगणनायकम् नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्री युगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवंद्यं सुकृतैकगम्यं स्तंभेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुर जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्र पुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देव कुमार संघे क्रीडन कुमारं जितवान् निजेन करेण चोत्तोल्यननर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तम श्रोत्रताले रपसारयन्तं स्मरेद् गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजुह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्थितमुखः सपायात् स्तम्भेरमास्यं घृसृणाङ्गरागम् सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं
सभी स्ममातुर निज पुष्करेण जलम समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थम मुदेशौ सकभाननोस्तु सिंचाम नागम शिशुभावमाप्तम केनापि सत्कारणतो धरित्र्याम वक्तारमाद्यम नियमादिकानाम लोकैकवंद्यम प्रणमामि विघ्नम आलिंगितम चारु रुचा मृगाख्या संभोगलोलम मद विह्वलांगम विघ्नौग विध्वंस सक्तमेकम नमामि कांतम द्विरदाननम तम हेरंब उद्यद्रविकोटिकांतम पंचाननेनापि विचुंबितास्यः मुनीन सुरान भक्त जनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस् तपोभिरुग्रं मनसा स्मरामि क्रीडा तटान्ते जलधा विभास्ये वेला जले लंबपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वंद्यं न च तस्य वंद्यः स्थाणुः परम रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या समाहित प्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्य संघं सविदारयेन्नः पूजां ते हनया स्तुत्यां स्तुवीत गणनायकम् नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लंबोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रीणीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्री युगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवंद्यं सुकृतैकगम्यं स्तंभेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावा नलदह्यमानं भक्तं स्वकीयं परिशिंचते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वंदे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चंद्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्ट चंद्रो गणपो वन्तान्नः पितुर जटाजूट तटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीद्र पुत्र्या निवारितः पातु सदा गजास्यः लंबोदरो देव कुमार संघे क्रीडन कुमारं जितवान् निजेन करेण चोत्तोल्यनर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर् हरिणाभिपदमं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद् भ्रमरावलीं वै तम श्रोत्र ताले रपसारयन्तं स्मरेद् गजास्यं निज हृत् सरोजे विश्वेशमौले स्थित जुहनु कन्या जलं गृहीत्वा निज पुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तित मुखः सपायात् स्तंभे रमास्यं घृष्णांगरागं
सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ सकभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नं आलिङ्गितं चारुरुचा मृगाख्यां संभोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंससक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तं पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदा तं विश्वेश्वरं वाग्भिरभिष्टुवन्तीं वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः पूजां ते हनया स्तुत्यां स्तुवीतगणनायकम् नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुरभुजं पाशवराभयानीं श्रृणीं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मा नमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडम् विनायकं तं शरणं प्रपद्ये भवाख्यदा वा नलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुग्धतया स्वकीयं भगनं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपो वन्तान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीद्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घेः क्रीडन् कुमारं जितवान्निजेन करेण चोत्तोल्यनर्त्य रम्यं दन्तावलास्यो भयतः सपायात् आगत्य योर्चैर्हरिणाभिपदमं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजुह्नुकन्या
जलं गृहीत्वा निज पुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तितमुखः सपायात् स्तंबे रमास्यं घृष्णांगरागं सिंदूरपूरारुणकांतकुंभं कुचंदनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर निज पुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ सकभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिंगितं चारुरुचा मृगाख्या संभोगलोलं मदविह्वलांगं विघ्नौघ विध्वंससक्तमेकं नमामि कांतं द्विरदाननं तं हेरंब उद्यद्रविकोटिकांतं पंचाननेनापि विचुंबितास्यहं मुनीन सुरान भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहित प्रीतिरतीव शुद्धः संसेव्यते चोन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः।